नमः सखीनां पुरोगानां चक्षुषे नमो दिवै नमः पृथिव्यै सप्रभां मे गोपाय एतभ्यः सभासदः तान्त्र्यावतः कुरु सर्वमायुर्वास्तां सर्वेभ्यः श्रीवैष्णवेभ्यो नमः। इदं ब्रह्म पुणिमहे ब्रह्मा पुनातु शुक्लां वरधरं विष्णुं शवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्त्यै यस्य दरदवक्त्राद्याः पार्षद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये प्रवतस्मार्तादिकं कर्म निखिलं येन सूत्रं
तस्मै समस्तवेदार्थविदे विखनसे नमः प्रतिस्मृतिनिधे पूर्णं शास्त्रकल्लोलसङ्कुलं विष्णुभक्तितकं शुद्धं वन्दे श्रीमनोन्नवं प्राणानाम्याम् ॐ भूः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपो ज्योतिरसामृतं ब्रह्म भूर्भुवस्वरोम् अस्यां श्रुतौ अस्या देवस्य वतो नारायणस्य श्रेयःपदे पुरुषोत्तमस्य श्रीभूनीलासमेतस्य श्रीश्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिसनादि सर्वतन्त्रपशुद्धं शान्तत्वं स पुण्यावाचकर्म करिष्यन्नादं निर्विघ्नानप्रसमाप्यर्थं विश्वक्सेनाराधनं तदङ्गपूर्वे करकाराधनं करिष्ये ओं धारासप्तश्मान् शेषु सरत्सरिभूर्देषु अपोपरिह्णन् प्रतिपादेश्ये घृणां दत्तां सर्गं शर्म इदमापस्वा श्रुतमा शान्ता शान्तमाश्वा शुतमा पुता पुतमा पुण्या पुण्यतमा मेध्या मेध्यतमां तां दृशाः पुता ब्रह्मपवित्रेण पुता सूर्यसरस्वै आपो वा इदं सर्वं विश्वाभूतान्यापः प्राणावापः पशवापो नमापो विराडापः छन्दाविशापो ज्योतिविशापो जविशापो सत्यमापः सर्वा देवतापो भूर्भवस्वरापोम् अस्मिन् कुम्भे गङ्गा सहितनावाहयामि एतेषु वर्णे सहस्रं ज्ञापाडाविदाः पुत्रा तेभ्यो नृसतोदविष्णुविश्वे देवा मुञ्चन्तमतस्वस्य वरुणमावाहयामि प्रेयसमावाहयामि रिक्तामृतमावाहयामि यादस्मृतिमावाहयामि वरुणाय नमः वर्णस्येदमासनं वरुणाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि एते प्लोतस्त्रोत्र्याभरण उपवीतपुष्पगन्धदौपदीपालङ्कारार्थाः इमे क्षता सर्वोपचाराः सर्वतीर्थलं पुण्यं पावनं सर्वकारणं विष्णुपादोद्धवं श्रद्धं सर्वमङ्गलदायिना करिष्यमाणसकर्मान्निर्घ्नसमाप्यर्थं विश्वक्सेनाराधनं करिष्ये विश्वक्सेनं चतुर्बाहुं शङ्खचक्रसमन्वितं व्याप्तिं शृङ्केतं शोष्पर्दवाहनं पूर्वाषाढोद्धवं देवं दक्षिणाकुमर्चेत् आग्नेयस्माद्दामेत्वाश्वेदात्तमेतोत्सम्भोः वैराजन्ते सुतनिदत्तां प्रेक्षां दिशोपदानामनादि यामे स्थान् दातों भोः पद्माकारं निले विश्वक्सेनमावाहयामि शान्तमावाहयामि हरमावाहयामि अभिधमावाहयामि सत्त्वत्नीं सूत्रतीमावाहयामि वामे ज्यामावाहयामि तत्त्वत्नीस्सेदमासनं विश्वक्सेनाय नमः इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि सर्वोपचारार्थम् अक्षतान् समर्पयामि विश्वक्सेन स्मृतो राजा भगवान् सर्वकर्मणा तस्मान्यानुपास्यता कर्मणान् विघ्नान्ते आरम्भे कर्मणान् विष्णुविज्ञानान् समाप्य च कुर्यात् सर्वभारस्य विश्वक्सेनस्य पूजनं भवद्विरग्नादः पुण्यः पुण्यां वाचयिष्ये ओं वाच्यतां सुपुण्याहं करोमि कुरुष्व स्वस्तप्रोक्षितम् अस्तु प्रजापतिप्रेतां प्रेतां भगवान् प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इतेह शुभान् वर्धन्तां वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इतेह शुभानि वर्धन्तां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापान् शाम्यन्त्वा इतेह शुभानि वर्धन्तां शुभानि ओं मतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधाभिः इदं विष्णुचक्रमे त्रेधानि देवनं समूढमस्वागं सुरे त्रीणि पदाभिचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन्ने विष्णोः कर्माणि पश्येतोः वृतानि वसुषि इन्द्रस्य जसखः तद्विष्णोः परमं पदं सदा पश्यन् सूर्यः दिव्येव चक्षुरातनं तद्व्यप्रासो वन्यवोजार्द्रवागं तत्सविन्दते विष्णोर्जत्परमं पदं द्रविणोदा द्रविणशस्त्रस्य द्रविणोदा शिरस्य प्रगिंसते द्रविणोदा वीरविदेशन्नो द्रविणोधाराः स्थितिर्घमायुः यत्पुण्यं नक्षत्रं तत्पट्कर्वितोपविशं यदा वै सूर्योदयति तन्नक्षत्रं नयति यावत् तत्सूर्यो गच्छेति तदन्यं पश्येति तावत् कृतयत्कारी स्यात् पुण्याः यवकृते ओं भूवतिपुरतिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदर्शनादि सर्वावृत्तन्तर्वशुद्धं शान्तत्वं स पुण्यावाचकर्म स्वकर्मणः स्थितिं भ्रन्तः भ्रन्तु कर्मणः पुण्यां कर्मणस्तु कर्मणः पुण्यां भ्रन्तः भ्रन्तु पुण्यां कर्मणस्तु करुणा पुण्यां भ्रन्तः भ्रन्तु पुण्यां कर्मणस्तु स्वस्त्रेन्द्रो तस्वास्त्रपूषा श्वेदाः स्वस्त्रस्तार्षोरिष्टेमि स्वस्तना बृहस्पति ददातु ओं भूवतिपुरतिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदर्शनादि शान्तत्वं स पुण्यावाचकर्मणि स्वस्तिं भ्रन्तः भ्रन्तु कर्मणे स्वस्ति कर्मणस्तिं भ्रन्तः भ्रन्तु कर्मणे स्वस्ति कर्मणः स्वस्तिं भ्रन्तः भ्रन्तु कर्मणे स्वस्ति रुद्ध्यास्मव्यनं सं सद्यां तदेवं तदयन्नोऽस्तु अनुराधानविषाद्यन्तः सञ्जीवेन सदस्वीराः ओं भूवतिपुरतिष्ठायां स्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं स्थण्डिलपरिदर्शनादि शान्तत्वं स पुण्यावाचकर्मणि वृद्धिं भ्रन्तः भ्रन्तु कर्मरुद्धतां कर्मणरुद्धिं भ्रन्तः भ्रन्तु कर्मरुद्धतां कर्मणरुद्धिं भ्रन्तः भ्रन्तु कर्मरुद्धतां वृद्धिः समृद्धिः पुण्या समृद्धिः आपोष्ठामय भोस्थानं
चेदादना मेहरणा चक्षुषे योपस्वतमर्दस्तस्य वादेतेन उषतीर्यो मातरः तस्मारङ्गमाभो शिक्ष्या जन्मधा आपो जनेधाजनः हिरण्यवर्णास्य पावकायाः जातः कस्मोजात्न्द्रः अग्नीया गर्भन्धद्रविरूपास्तानाभसकुस्वना भवन्तु पवमानस्वर्जिनः पवित्रेण विचर्षिणिः यः पोदासमनात्मा पुनन्तमाडवजाः पुनन्तमाधिया पुनन्त विश्वायवः जातवेदः पवित्रवते पवित्रेण पुनाहिमा शुक्रेण देवदिद्यते अग्ने कृत्वा कृतुम्रणु येन देवाः पवित्रेण आत्मानं पुनदेस्ताः तेन सहस्रधारेण पवमान्यः पुनन्तमां प्राजापत्यं पवित्रमुः ततोऽद्यामुगं हिरण्मयमुः तेन ब्रह्मविदाभयं पोतं ब्रह्म पुनीमहे इन्द्रस्य नीते सहमाप्नातु सोमस्वस्त्यावरणः समीक्षाः यमो राजाः प्रम्नाभिः पुनात्मा जातवेदा मूर्जयन्त्वाप्नातु तच्छयोरावृणीमहे गातं यज्ञाय गातं यज्ञमते दैवीः स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं च गातुभेषणं षण्णास्तद्विपदेः षञ्चतुष्पदे ॐ शान्तिः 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 प्राच्याहान्ति देवार्तुजा मार्जयन्तां दक्षिणायान्ति श्मासाः पुत्रा मार्जयन्तां प्रतीच्यान्ति शीघ्रः पशवः मार्जयन्तां उदीच्यान्तिशापोषदेव वनस्पतयः मार्जयन्तां ऊर्ध्वायां यज्ञसंवत्सरो यज्ञमतिर्मार्जयन्ताम् अथोदराधरे नागेभ्यो मार्जयन्ताम् वास्तोष्पदे प्रजानि यस्मान् स्वावेशानिमिव भवानः यत्ते महे प्रजन्नो शश्वशन्ये दद्दपदे शंसदस्पदे वास्तोष्पदे शक्मया संसदा ते सक्षीमि शरण्या गातमत्याः आवक्षयमोदय गेवरन्नो यूजम्बातस्तस्तविसदानः अमीवः वास्तोष्पदे विश्वारूपाण्या विषन्ने सखास्यैव येदिनः अणोरणीयान् महतो महीयानात्मा गुहायानि दोस्यन्तः तमः कृतं वत्सदिवीतशोको धातुः प्रसादान् महिमानमीशं सप्तः प्राणा प्रवन् सप्ताः सप्ताच्च समितः सप्तजिह्वाः सप्त इमे लोकाय शरन्ति प्राणा गुहास्यां निहताः सप्त सप्ता वर्णान्मा सक्सेनान्मः पुनः पाद्याचं सर्पयामि वर्णान्मा सक्सेनान्मः यथा वासा गुणोभारं निवेदयामि ताम्बूलं सर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि शोभनार्थं क्षेमाय पुनरागमनाय च
ओम भूः अतिवरोचनस्तायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् प्रतिसर देवतापूजां च करिष्ये। ओम सजीवो हव्या षण्णानसत्तान्तसोर्जातां स्वयंभरक्रीं तीं ताय नागराजमावाहयामि सहस्रेशमावाहयामि शेषमावाहयामि अनन्तमावाहयामि। प्रतिसरदेवताभ्यो नमः। इदमासनम् इदं पाद्यं समर्पयामि इदमर्घ्यं समर्पयामि इदमाचमनं समर्पयामि। सर्वोपचारार्थम् अक्षतान् समर्पयामि। हरिः ओम स्वस्ति नः वेदामश्विना भगः स्वस्ति देवैर्नरुणः स्वस्ति पूषां सरोदादनः स्वस्ति द्यावाः पृथिवी सुचेतना स्वस्तेः वायुं बभ्रामहे सोमं स्वस्ति भुवनस्य स्पतिः बृहस्पतिं सर्वगणं स्वस्ते स्वस्ते आदित्यासो वन्दनः विश्वे देवानोः अद्य स्वस्ते वैश्वानरो वसुरग्निः स्वस्ते देवा अवन्त्रिभुवः स्वस्ते स्वस्ति नः रुद्रः पात्वं वसः स्वस्ति मित्रावरुणा स्वस्ति वत्यरेवती स्वस्ति न इन्द्रश्चाग्निश्च स्वस्ति नः इदे कृधि स्वस्ति बन्धा मुनितिरेम सूर्या चन्द्रमसामिव पुनर्थताघ्नता जानता सङ्गमेमहि स्वस्तेनन्ताक्षमरिष्टनेमिं महद्धूतं वायसं देवतानाम् असुरघ्नमिन्द्रासकं समत्सु बृहद्दसो न वारुहेम अंहों च माङ्गिरः सञ्जयञ्च स्वस्त्याः त्रयं मनसा सदाक्षं प्रेतपाणिशरणं प्रपद्ये स्वस्तं बाधे स्वयन्नोऽस्तु शुभं शुभम्।
विशस्पतिरुत्रहां दोषि ऋषेन्द्रः परयेतनस्तदा भयङ्करः इदं विष्णुर्विचक्रमे त्रेधानदेवतं समूढमस्य भागं सुरे विष्णुः परमः पुराणः परो लोकानामिदोदात्मन् भवते भवाय रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु प्रहामतोऽसि ऋषेन्द्रः परयेतनस्तदा भयङ्करः श्रिये जातश्रिय आनर्याय श्रियम्बयो जलदृभ्यो दाति श्रियम्बसानामृतत्वमायन् भवन्ति सत्या समिधां दद्रौः श्रीदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु स्वस्तदा विशस्पतिरुत्रहामतोऽसि ऋषेन्द्रः परयेतनस्तदा भयङ्करः मेधिनी देवी वसुन्धरा स्यादुसुधा देवी वासवीः ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः भूदेव्यै नमः रक्षाबन्धनसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु ओं भूः अतिपुरोत्कृष्टायामस्य श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गम् आहारहोमकर्म ऋष्ये ओं ये तोन्मिन्द्रं सवाहां शुद्धं शुद्धेन साम्नाः शुद्धैरुक्तैर्वाः वृद्धांशं शुद्धाशीर्वाहान्मुक्तु नमाजन्तां मय्याशीरस्तमय देवहूति देव्या होताराभणन्तपूर्वैरिष्टास्यां तन्वा सुवीराः नक्ष्ये जन्तुम्यान् हव्यागोतस्तत्यामन सौम्यस्तु येनो मानिगाहं गतमर्चनाहं विश्वे देवासो
अधिवोचतामि बुद्धन्यमानमस्यामेध्यं पाप्मानं भजमानस्सन्तु शिवानस्सन्तु परिदश्च सन्ना माता पृथिवीतोकसादा पोतः धनेन सौम्या कृणद्धं वृषणा होतविशति जातवेदो भुवनश्रेते हिंसदपसर्जनिश्चितेः अग्निमश्वत्थादेव्यवान् उपावरोह जातवेदः पुनस्तन् देवेभ्यो हव्यम्बो न प्रजानन् आयुःप्रयाग्मरीमस्मादेश श्रुतिदि अनोद्रोणे ऐतेन मुनिस्व हनुमतेन मुनिस्व सरस्तेन मुनिस्व देवसवितः प्रसुव ब्रह्मजज्ञानं ब्रह्मदस्सादृशिमस्रच वेनावः अबुद्ध्यात्माश्विष्टाश्चनुमदशिव ओं भू ब्रह्मणमावाहयामि ओं भो प्रियात्मावाहयामि ओं स्व पितामहमावाहयामि ओं भूर्भुवः स्वः हिरण्यगर्भावाहयामि ब्रह्मस्येदमासनं सोमोधेनुं सोमर्मन्तं सोमो वीरं कर्मं दातु साधन्यं त्रिकं सभेमित्रश्रवणं यदातस्मै ओं भू सोमावाहयामि ओं भूर्यज्ञाङ्गमावाहयामि ओं स्व इन्दुमावाहयामि ओं भूर्भुवः स्वश्चन्द्रमावाहयामि सोमस्येदमासनं ब्रह्मन् प्रोक्षिष्यामि प्रोक्षयज्ञं देवतावृद्धेत्तन्नागस्सपृष्टेजमानोऽस्तु सप्तर्षीनागसदामत्रमग्निमजमांशदेः ओं प्रोक्ष सोमप्रोक्षिष्यामि प्रोक्षयज्ञं देवतावृद्धेत्तन्नागस्सपृष्टेजमानोऽस्तु सप्तर्षीनागसदामत्रमग्निमजमांशदेः ओं प्रोक्ष पवित्रेः स्तो वैष्णव्यस्तज्ञेः स्तवायुभूतेस्तविष्णर्मणसाभूतेस्त परसर पवित्रेः स्तो वैष्णव्यो देवसविदप्रसवनात् त्वच्छद्रेण पवित्रेण वसोत्सूर्यस्य रश्मिभिः विष्णवे नमः विष्णोस्तु वोसि दक्षिणतो विष्णोस्तु वोसि पश्चिमतो देवेभ्यः विष्णोस्तु वोसि श्रुतासि घृतासि ध्रुवासि तारणासि वानस्पत्यो देवेभ्यः सिन्धस्व ब्रह्मण्णवः प्रणेष्यामि यजमानवादमिच्छा प्रणयज्ञं देवतावृद्धेत्तन्नागस्सपृष्टे यजमानोऽस्तु सप्तर्षीनागं सुधामत्रळगस्तत्रयं यज्ञं यजमांशदेः ओं प्रणय सोमापः प्रणेष्यामि यजमानवादमिच्छा प्रणयज्ञं देवतावृद्धेत्तन्नागस्सपृष्टे यजमानोऽस्तु सप्तर्षीनागं सुधामत्रळगस्तत्रयं यज्ञं यजमांशदेः ओं प्रणय को वः प्रणयतु स प्रणयत्पो देवी प्रणयज्ञं संसादयन्तनः इदं वदन्तेः कृतमुष्टावदागसहस्रपुरुषं यजमानेऽन्यञ्चदेः को वो विनक्तु समो विनक्तु अम्यतान् देवृषः पात्रान् देवयज्ञायैः दक्षिणप्रदो ब्राह्मण तीर्थेन प्रजातमावाहयं ब्रह्माणमावाहयं इन्द्रमावाहयम् अग्निमावाहयं सोममावाहयम् अग्निमावाहयं सोममावाहयम् अग्निसोममावाहयामि प्रजापतिमावाहयं ब्रह्माणमावाहयम् इन्द्रमावाहयं वसोनावाहयं मरुतमावाहयं रुद्राणावाहयामि अपापसृष्ट्या श्रीमहाविष्णुमावाहयामि बृहस्पतिमावाहयं मित्रमावाहयं वरुणमावाहयम् आदित्यानावाहयं विष्णुमावाहयं भूषणमावाहयामि कक्षदेवोत्सवमावाहयामि उपासनयज्ञमावाहयामि यज्ञदेश्वान् देवानावाहयामि सर्वदेवानावाहयामि आज्यवागे प्रजापतिष्ठनपान्द्राष्टनपाग्नेष्टनपां सोमाष्टनपाग्नेष्टनपां सोमाष्टनपामि अग्निशोमाहाभ्याञ्जष्टनपां प्रजापतिष्ठनपां ब्रह्मणेष्टनपां इन्द्राष्टनपां वसुभ्योष्टनपां मरुद्भ्योष्टनपां रुद्रेभ्यो इष्टनपामि अपापस्पृश्य ओं श्री महाविष्णवेष्टनपां मित्राष्टनपां वरुणाष्टनपां आदित्येभ्योष्टनपां देवेभ्यो देवेभ्योष्टनपामि सर्वदेवेभ्योष्टनपामि आज्यं त्रिप्रतिश्रयामि चरुं त्रिप्रतिश्रयामि अग्ने ज्योतिषि समिति स्वाहा अमृतपरसुमारुणमसि अंतरतारादयः प्रत्यक्षनक्ष प्रतिष्ठारादयः चिक्स्वाम्ना त्वच्छिद्रेण पवित्रेण वसोत्सुरस्रस्वे स्वाहा वाक्पतिस्वाम्ना त्वच्छिद्रेण पवित्रेण वसोत्सुरस्रस्वे स्वाहा देवस्तासुविदाप्ना त्वच्छिद्रेण पवित्रेण वसोत्सुरस्रस्वे स्वाहा अक्षताचरिभिरिमामे अग्निष्टिकाधेनवस्तन्त्वेकाच चायतंच नीतंच प्रेतंच अद्भुतंच निर्भुतंच समुद्रश्च मज्जंतांच वरुणान्मः वायुवेन्मः कुबेरान्मः ईशानान्मः ब्रह्मणेन्मः सोमान्मः अग्नेन्मः जातवेसेन्मः सोर्सेन्मः अविरप्रसेन्मः पंक्तिरासेन्मः विसर्प्रेन्मः वैश्वानरान्मः अग्निपुरुषान्मः इतेन मन्यस्व अनुमतेन मन्यस्व सरस्वतेन मन्यस्व देवप्रसुवा षष्टिशतसहस्राः नितमक्षमर्भुतमानया अयन्तीत्मा आत्मजातवेदस्तेनेद्वत्सवधेजेद्वद्धेजास्मान् प्रजया पशुभिब्रह्मोत्सेनान्नाद्येन सेन्द्रिय अस्मिन् औपासनाग्निन्दे ब्रह्मन् समुद्धम् आधास्ते आधस्वा समेधे स्वाहा वायुव्यादाग्नेयन्तं प्रजापतिये स्वाहा निरित्यादेशानन्तम् इन्द्राय स्वाहा अग्ने स्वाहा सोमाय स्वाहा अग्निशोमाभ्याग स्वाहा प्रजापतिये स्वाहा ब्रह्मणे स्वाहा इन्द्राय स्वाहा वसुभ्यः स्वाहा मरुद्भ्यः स्वाहा रुद्रेभ्यः स्वाहा अपापस्पृश्य ओं श्री महाविष्णवे स्वाहा बृहस्पते स्वाहा मित्राय स्वाहा वरुणाय स्वाहा आदित्येभ्यः स्वाहा अश्विभ्याय स्वाहा पूष्णे स्वाहा कक्षाय स्वाहा अक्षय सोमाय स्वाहा उपासनयज्ञाय स्वाहा यज्ञदुष्वेभ्यो देवेभ्यः स्वाहा सर्वदेवेभ्यः स्वाहा द्रव्याभिगार्या चर्मसावित्र्या गृहीत्वा ज्योति ओं भू स्वाहा ओं भो स्वाहा ओं स्व स्वाहा ओं भोर्भो स्व स्वाहा
ऐतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितः प्रासावीः ओम भूतिविरोक्तिष्ठायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सर्माङ्गम् आघार होमान्ते सर्वमन्त्रिपर्यात्रनाथ प्रायश्चार्थम् अतो देवाय वैष्णवं होष्ये ऐतेन मनिस्वा नमतेन मनिस्वा सरस्तेन मनिस्वा देवदप्सुवा ओम अतो देवाः वन्दनतो विष्णुचक्रमे पृथिव्या सप्तधां विश्वाः इदं विष्णुचक्रमे त्रेधान देवदं समूढमस्वां श्रेय स्वाहा त्रीणिचक्रमे विष्णुगोपादाभ्यः तदो धर्मान् धारयन् स्वाहा विष्णोः कर्मान् विशेषतोः वरदानं विश्वसे इन्द्रस्य जसकः स्वाहा तद्विष्णोः परमं पदं सदा संसूर्यः दिवि वचक्षरादग् स्वाहा तद्विप्रासो वन्यवोजार्ध्रुवागं दत्सविन्दते विष्णोर्यत्रं पदग् स्वाहा ओम भूस्वाहा ओम भूस्वाहा ओम स्वस्वाहा ओम भूर्भुवः स्वाहा ऐतेन मुखस्थाः नमतेन मुखस्थाः सरस्तेन मुखस्थाः देवसवितः प्रासावीः చూచి చూచి నీ పెండికి సోవానా పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి నీ పెండికి సోవానా పాడి ముగాక నీ చేతలిట్టివని మేమెంచగలమా చూచి చూచి
मध्ये भरतवर्षे महासरोवराकार 50 कोटि योजन विस्तीर्ण भूमंडले लक्षयोजन विस्तीर्ण जम्बोद्वीपे दंडकारण्ये प्रजापति क्षेत्रे कर्मभूमौ अवंति कुरुक्षेत्रादि समभूमध्यरेखायाः पूर्वदिग्भागे श्री आदिवराह क्षेत्रे मम अनेक जन्मसु यह जन्मनि जाय दक्षिणपर्यन्तं बाल्य यौवन कौमारवार्धिकेषु रहसि प्रकाशे च आवृत्तानावृत्त महापातकादि समस्त दुरितक्षयार्थं दशपूर्वेषां दशापरेषां मत्वंशानां मातृवंशानां सर्वेषां पितॄणां कुम्भीभागलोहितदामः सङ्घातपकालसूत्रादि विदेभ्यो महाघोरेभ्यो नरकेभ्यः उत्तीर्य तिरैश्वर्यमण्डपर्यन्तं कृतराशेर्वशास्त्रावसाने एकैकतरावकर्षक्रमेण सर्वराष्ट्रपतिसंहितकाले श्रीहरिलोके निवाससिद्ध्यर्थं त्रिगुणिगुदाग्निष्ठामत्राप्ताप्तोर्यां शान्तवनवाजपेय पौण्डरीकाश्वमेधादि शतक्रतपुण्यफलावाप्त्यर्थम् आमोद प्रमोद सम्मोद वैकुण्ठाख्यलोकेषु सालोक्य सारूप्य सामीप्य सायुज्य चतुर्विधमोक्षफलसिद्ध्यर्थं परव्यूह अन्तर्यामि अर्चावतारस्वरूपरुणवैः भृग्वादिभिर्मन्वादिभिर्दिव्यवशिष्टादियुक्तगृह कन्यादानकल्पोक्त कन्यादानमहादानं करिष्ये अस्य श्रीमदादि नारायणस्य अनेककोटि ब्रह्मांड नायकस्य अनंत कल्याण गुणगण गांभीर्यस्य दिव्यमंगल विग्रहस्य शंखचक्रकला पद्मांकित कोटि सूर्य प्रकाशकस्य श्रीमतो वैकुंठ नायकस्य श्रीमद्वैखानस आगमोक्त प्रकारेण आंगीरस बृहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य परव्यूहवन्तर्यामि अर्चावतार रूपस्य श्री महाविष्णोः परब्रह्मणो नत्रे आंगीरस बृहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य जगत्कारणभूतस्य मूलप्रकृति स्वकीयमानस्य त्रिगुणात्मकस्य गुणत्रय कर्मणो ख्यातिवशात् उत्पत्तिस्थितिरे कारणभूतस्य श्री महाविष्णोः परवासुदेवशर्मणः पौत्राय आंगीरस बृहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवस्य समस्त देवतागण निकुट मकुट मणिगण विजृंभित पादारविन्दस्य श्री महाविष्णोः आदिनारायण शरणः पुत्राय आंगीरस बृहस्पत्य भारद्वाज त्रयार्षेय प्ररान्वित भारद्वाज गोत्रोद्भवाय भक्तलोक परिपालनाय किरीटहार केयूर दिव्याभरण भूषिताय कौस्तुभालंकृताय दिव्य पीतांबरधराय निजावताराय स्वर्ण गरुडवाहनारूढ़ाय अचिंत्य दिव्याद्भुत नित्य यौवन स्वाभावलावण्य तेजो रत्नाकराय अखिल शाखाध्यायिनो श्रवण नक्षत्रे मकर रासु जाताय श्री श्रीनिवास स्वामी परब्रह्मणे वराय ऋग्यजुस्सामधर्वण सकल वेदाध्यायिनीं भार्गवच्चवनाप्नुवाणारू वेदल पंचार्षे प्ररान्वित भार्गवसगोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेवित पादारविन्दां श्री महाविष्णोः वक्षस्थल निवासिनीं अनंतगुणात्मिकां भृगो संकल्पतनयां भार्गवीं उत्तर फल्गुनी नक्षत्रे कन्या रासु जातायां श्री श्रीदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि ऋग्यजुस्सामधर्मण सकल वेदाध्यायिनीं काश्यप आवत्सारणैध्रुवत्रयार्षे प्ररान्वित काश्यपस्तोत्रोद्भवीं सर्वालंकारवतीं सुरांगना संसेवित पादारविन्दां श्री महाविष्णोः अत्यंत मनोहरीं कश्यप प्रजापतेः संकल्पतनयां काश्यपीं रेवती नक्षत्रे मीनरासु जातायां श्री भूदेवी नाम्नीं इमां कन्यां ऋणीद्वमे दास्यामि कन्यां कणसम्पन्नां कनकाभरणैरुदां दास्यां विष्णवे तुभ्यं ब्रह्मलोकं जिगीर्षया सालंकृतां मां साध्वीं सुशीलाय सुमेधसे प्रेतोऽहं प्रयच्छामि सर्वकाम्यार्थसिद्धये विश्वम्भरा विश्वरूपा साद्गुण्य सर्वदेवता इमां कन्यां प्रदास्यामि श्रीनाथ कमलापतिः कन्यादानसमुहूर्तोऽस्ति भवन्तो महान्तो न गृह्णन्तु सुमुहूर्तोऽस्तु
प्रजापतिस्त्वामुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं वधूरिभागं समेतपश्यत सौभाग्यमत्वै दत्ताजाधास्तं विपरेतना श्रिये जातश्रिय निर्याय श्रियम्बुजो जरदिभ्यो दाति श्रियम्बसानामृतत्तमायन् भवन्तु सत्या समिधां दद्रौः श्रीदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो निवृण्णन्तु सुमुहूर्तोऽस्तु प्रजापतिस्त्वामुखं राजानमसृजत तन्त्रयो वेद अन्वसृज्यन्त तान् हस्ते कुरुत अथा सीता सावित्री सुमङ्गलीर्यं वधूरिमागं समेतपश्यत सौभाग्यमत्वै दत्ताजाधास्तं विपरेतना माङ्गल्यं तन्तुनानेन लोकरक्षणहेतवे कण्ठे बद्धावशुभगे रक्षत्वं भवनत्रयं भूदेव्यै नमः माङ्गल्यधारणसमुहूर्तोऽस्ति भवन्तो महान्तो निवृण्णन्तु सुमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చలి చంద్రముఖము సిరుల నాయకుడు కలువల కన్నుల కడుజూచే చెలువ సూర్య తేజపు పతిని మరలా చెలువ సూర్య తేజపు పతిని మరలా జలజాక్షంబుల సతియును జూచే జలజాక్షంబుల సతియును జూచే ఒకరికొకరి అన్యోన్యము చూడరే సకలము నెరిగిన సరసులే వీరు ఒకరికొకరి అన్యోన్యము చూడరే తారని బింబాధరితో రమణుడు కోరి చిలుక పలుకుల పలికే తారని బింబాధరితో అగ్నిరేతపసమో దేవతానాగం సోహస్య ప్రియాం చతుర్భాషాత్ తదేకం రాజావృణోన్మనితాంధే స్త్రీపుత్రవన్నరోధా సహ ఇమామగ్నిస్త్రాయతాంగారభత్య ప్రియాం చతుర్భాషాత్ తదేకం రాజావృణోన్మనితాంధే స్త్రీపుత్రవన్నరోధా సహ ఇమమే వర్ణస్త్రీయముద్వాసముడియా తాం వత్సరాజకే సహ తత్వాయం బ్రహ్మణా వందమానసాశాః శేషమానోభిర్భిః అహేడమానోర్ణయః బోద్ధర్షం సమానాయ ప్రమోషే స్వాహ తన్నోగ్నివర్ణస్య విద్వాన్ దేవస్యేడవయాశిష్టాః యజుష్ఠా పండితమస్సోహిజానో విశ్వాద్వేషాగం సుప్రముత్యత్స్వాహ తత్తన్నోగ్నేమో భవతి నేదుస్యాస్యావ్సవ్యష్టౌ అవయక్షుణవర్ణం రాణో విహిమిడిగిం సుహోనేతి స్వాహ తమగ్నే అయాస్యాసన్మనసాయతః
हयासन हव्यमूषे यानो देहि वह जग स्वाहा ओम भू स्वाहा ओम भू स्वाहा ओम स्व स्वाहा ओम भूर्भुव स्व स्वाहा ऐते नमः स्थाः नमते नमः स्थाः सरस्ते नमः स्थाः देवसवितः प्रासावीः ओम भूवद्विरक्ष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं लाजहोमं होष्ये ऐतेर्मनिस्वा नमतेर्मनिस्वा सरस्तेर्मनिस्वा देवसवितः प्रसवा इमां लाजान्ति आज्यमविगार्य इमां लाजानोपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्युपब्रूते अग्नौ लाजानोपन्ति दीर्घायुरस्तिरेपतिरेधन्ताम् ज्ञातयो मम स्वाहा उदाजुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य सुष्मेणो दस्थामृतागम् अनु विश्वावदत्वया विजं धारावदन्यायव अतिगाहे महेद्विषः इमां लाजानोपामि समृद्धिकिरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्युपब्रूते अग्नौ लाजानोपन्ति दीर्घायुरस्तिरेपतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य सुष्मेणो दस्थामृतागम् अनु विश्वावदत्वया विजं धारावदन्यायव अतिगाहे महेद्विषः इमां लाजानोपामि समृद्धिकरणान् मम तुभ्यन्तसंवरणां सदग्निरनुमन्यताम् यन्नार्युपब्रूते अग्नौ लाजानोपन्ति दीर्घायुरस्तिरेपतिरेधन्ताम् ज्ञातयो मम स्वाहा उदायुषा स्वायुषोदोहदेनागमृथेनोत्तर्जन्यस्य सुष्मेणो दस्थामृतागम् अनु विश्वावदत्वया विजं धारावदन्यायव अतिगाहे महेद्विषः ओम भूस्वाहा ओम भूस्वाहा ओम सुस्वाहा ओम भूर्भुवः स्वः स्वाहा ऐते नमः स्थाः नमते नमः स्थाः सरस्ते नमः स्थाः देवसवितः प्रासावीः ओम भूहतिप्रत्यष्टायामस्यां श्रीनिवासस्वामिनः वैवाहिकोत्सकर्माङ्गं सर्वदोषप्रायश्चित्तार्थमुतो दिवैतवैष्णवं होष्ये ऐतेर्मनिस्वा नमतेर्मनिस्वा सरस्तेर्मनिस्वा देवसवितः प्रसवा ओम मतो देवाहं तनतो विष्णुचक्रमे पृथिव्या सप्तधाम स्वाहा इदं विष्णुचक्रमे त्र्यधानि देवदं समूढमस्वां श्रेय स्वाहा त्रीणि पदाब्जक्रमे विष्णुगोपादाभ्याधर्मान् धारयन् स्वाहा विष्णोः कर्माणि पश्येतः वृतानि पश्ये इन्द्रस्य जसखा स्वाहा तद्विष्णोः परमं पदं सदा प्रसंसूर्यः दिवि वचक्षादग् स्वाहा तद्विप्रासः पञ्चमोजाध्रुवागं दस्वन्ते विष्णोर्यत्रं पदग् स्वाहा ओम भूस्वाहा ओम भूस्वाहा ओम स्वस्वाहा ओम भूर्भुवः स्वः स्वाहा ऐते नमः स्थाः नमते नमः स्थाः सरस्ते नमः स्थाः देवसवितः प्रासावीः ओम भूवद्विरक्ष्टायामस्यां वैवाहिकोत्सकर्माङ्गं कर्मसाफलसिद्धं वरिष्ठातन्त्रं करिष्ये ऐते नमनिस्वा नमते नमनिस्वा सरस्ते नमनिस्वा देवसवितः प्रसवा यतस्य कर्मणातिरितं विद्यानेन महाकर्मज्ञस्य षष्ठाहतं करोतु स्वाहा अग्नेये षष्ठकृते स्वतः कामानां समुत्रित्रे स्वाहा अग्नेये स्वाहा अग्नेन्नादाय स्वाहा अग्नेन्नवदये स्वाहा प्रजापतये स्वाहा इन्द्राय स्वाहा विश्वेभ्यो देवेभ्यः स्वाहा सर्वाभ्यो देवताभ्यः स्वाहा सर्वत्रैवादृष्टं सर्वत्रैवानादृष्टं देवतमस्मै स्वाहा अग्नेये षष्ठकृते स्वाहा वास्तुपदे नमः वास्तुपदे स्वाहा यन्मात्मनां इन्दाभूदग्निस्तत्पुनराः जातवेदावचिष्णे स्वाहा पुनर्ग्निचक्षुरात्मनिन्द्रो बृहस्पतिः पुनर्म्यश्वाजवं चक्षात्मक्षो स्वाहा इष्टेभ्यः स्वाहा वसिष्ठेभ्यः स्वाहा बेजन्दृष्टे स्वाहा निष्कृत्यै स्वाहा द्योराध्यै स्वाहा देवीभ्यः स्वाहा तनूभ्यः स्वाहा वृद्ध्यै स्वाहा समृद्ध्यै स्वाहा सर्वसमृद्ध्यै स्वाहा आश्रावितमत्याश्रावितं षट्कर्मतिनोक्तं च यज्ञे अतिरिक्तं कर्मणो क्षेनं ज्ञपर्वान् प्रतिनिधिकल्पयन् स्वाहा कृतार्देवान् स्वाहा यथोः शेषधीमहि स्वाहा समिधस्य तेजोस्य तेजो मैधेः स्वाहा यमस्य धीमे त्योर्मे पाहि स्वाहा सूर्यस्य धीमे चक्षुर्मे पाहि स्वाहा सोमस्य धीमे चित्तं मे पाहि स्वाहा वायोर्धीमहे प्राणान् मे पाहि स्वाहा ब्रह्मणो धीमहे बुद्धिं मे पाहि स्वाहा सप्तते अग्ने समिध सप्तहिपा सप्तः सप्तामप्रियाणि सप्तहोत्राः सप्धात्वा इन्ति सप्तयो निरावण स्वाग्नेन स्वाहा अग्निर्भुक्तं वेदिर्भुक्तं द्योर्भुक्तं पृथिवीभुक्तं वोषधिर्वास्य भुक्तं अग्निजीर्णं वेदिर्जीर्णं द्योर्जीर्णं पृथिवीजीर्णं वोषधि वनस्पतिं दर्वास्य जनक स्वाहा समन्तां भविष्यावतेन समादिते
समिन्द्रेण विश्वेभिर्देवेभिरन्तां दिव्यं नभो गच्छति यस्वाहा सप्तते अग्ने समिदः सप्तैश्वा सप्तशः सप्ताम प्रियाणि सप्तहोत्राः सप्तधात्वा इन्द्रे सप्तयोनिरावृणस्वावितेन स्वाहा ऋतदान विद्वान् सप्तजेन पूर्णमाहुतिञ्जो मनसा प्रजापते स्वाहा अग्निस्त्रिपदो वेदस्त्रिपदो ज्योतिस्त्रिपदो पृथिवीस्त्रिपदो ब्रह्माद्या स्त्रिप्यन्तां वशुन्धराद्रिपयन्तां पवित्रं मे भूयात् स्वाहा पूर्णमे भूयात् स्वाहा तत्सन्मे भूयात् राजाः देवात्रा मार्जन्ता दक्षिणः दिक्पालः अतो द्राद्रे नागेभ्यः मार्जन्तां दक्षिणतः परेपणया पश्चिमतः परेपणया उत्तरतः परेपणया दक्षिणतः विष्णुः सहनमसि पश्चिमतः विष्णुः सहनमसि प्राच्यां विष्णुः सहनमसि सर्वाण्यान् सम्मुच्य ग्रन्थिं विसृज्य अद्भिः प्रोक्ष्य आप्यायन्त्वामिति जुहोति आप्यायन्त्वामापोषधिवमृदां प्रशदय अग्निमारतयोद्धूतिः आदित्यः सोमो नमः त्रियायुषं जमदग्नेः कश्यपस्य त्रियायुषं त्रिदेवानाः त्रियायुषं तन्मेऽस्तत्रियायुषं दीर्घायुस्वाज बलाज शताज शतं च वर्षते त्रियायुषम् दीर्घायुत्वाज बलाज शताज शतं च वर्षे त्रियायुषम् आपो विष्टामयो भवस्तान ऊर्जेदातना महेरणाय चक्रे देवपुरमस्तस्य गतिरिव मात्रः तस्मारङ्गमावोषुत्यायुमुखः आपो जनेयथाजनः यत्तेज्ञे देवस्तेनाहं देवस्य भूयासं यत्तेज्ञेवर्तस्तेनाहं वर्तस्य भूयासं यत्तेज्ञे हरस्तेनाहं हरस्ते भूयासं मयि मेधां मयः प्रजां मयज्ञस्तेजो दातु मयि मेधां मयः प्रजां मैसूर्गान्मातोर्नवाः विराजमानस्तमध्या समार्षपोरोहिताक्षसूर्य पश्चिन्मनसापनातु ओं च मे सहश्च मे ज्ञपते नमश्च यत्येः ज्ञानं तस्मै तस्मै ते नमः कायेन वाचा मनसेन स्वभावात् करोमि यद्य सकलं परस्मै श्रीमन्नारायणाय समर्पयामि ब्रह्मणे नमः सोमाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः यथास्थानं प्रवेशयामि अग्निपुरुषाय नमः अजोभरं निवेदयामि गुरोभरं निवेदयामि अजोभरं निवेदयामि अग्निं आदित्यं प्रयच्छामि सर्वं श्रीभूनीलासमेत श्रीनिवासार्पणमस्तु।
विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ